ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे पञ्चषष्टितमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पञ्चषष्टितमे पाठे सर्वादौ तावत् वयं तत्र कृञ् इति शब्दविषये, वस्तुतः मूलतः कृञ्च् इति शब्दः चकारान्तः, तद्विषये पठितवन्तः। तस्य नाम कृञ्कृञ्चौ, कृञ्चः इत्यादीनि सर्वाणि अपि रूपाणि दृष्टानि। ततश्च चकारान्तेषु शब्देषु एव अग्रे तत्र पयोमुच् इति शब्दः पठितः। तस्य च पयोमुक्, पयोमुग्, पयोमुचौ, पयोमुचः इत्यादीनि रूपाणि साधितानि। तदनन्तरं चकारान्तेषु शब्देषु अन्तिमः शब्दः अस्माभिः पठितः सुवृश्च इति। तस्य चकारान्तस्य वृश्च इत्यादिना सूत्रेण षत्वं स्कोः संयोगाद्योरन्ते च इत्यनेन सलोपः। यतोहि तत्र शकारः यः भवति सः च्युत्वद्वारा लब्धो भवति, तस्य सलोपः तत्र विधीयते। ततश्च जस्त्वचर्त्वयोः कृतयोः सुवृट् सुवृड् इति रूपं प्रथमाविभक्तेः एकवचने लभ्यते, रूपद्वयं लभ्यते। ततः सुवृश्चौ सुवृश्चः, सुवृत्सु सुवृत्सु इत्यादीनि अन्यानि अपि रूपाणि अस्य सुवृश्च इति चकारान्तस्य रूपस्य अस्माभिः पठितानि। तदनन्तरं तकारान्ताः शब्दाः अस्माभिः पठितुम् आरब्धाः। तत्र महत् इति कश्चन शब्दः तकारान्तः, तस्य मूलतः प्रकृतिप्रत्ययविभागं दर्शयितुकामः ग्रन्थकारः उणादिसूत्रमेव साक्षात् तत्र उपस्थापितवान्। तत्र वर्तमाने पृषद् बृहन् महत् जगत् शत्रुवच्च एते निपात्यन्ते, शत्रुवच्च येषां कार्यं भवति इत्युक्तं। तत्रैव महपूजायाम् इति धातोः अतिप्रत्ययान्तः महत् शब्दः अत्र निपातितः इति अस्माभिः व्याख्यागते विवरणे ज्ञातम्। सान्तमहतः संयोगस्य इत्यनेन दीर्घः भवति। ततः अपि पूर्वं तत्र मूले उक्तम् उगित्वान् नुम्, नाम अत्र उगित्वान् नुम् भवति, तदनन्तरं दीर्घो भवति। अतः महानतसु सोर्लोपः भवति, संयोगान्तलोपः भवति, तकारस्य लोपः भवति, महानु इति तत्र रूपं लभ्यते। तस्य व्युत्पत्तिः उक्ता मूले मह्यते पूज्यते इति महान्, नाम अत्र अतिप्रत्ययः यः विहितः सः भावे इति, न तु कर्तरि इत्यपि तत्र अस्माभिः व्याख्यायां दृष्टं श्रुतम्। तत्र भावेन कर्मणि अतिप्रत्ययः क्षन्तव्यः, यतोहि कश्चन जनः तत्र पूज्यते खलु, कर्म तत्र अस्ति एव। अस्तु,
तदनन्तरं महान्तौ, महान्तः, महान्तम् इत्यादीनि रूपाणि साधितानि. सम्बोधने तु हे महन्, ततः महतः, महता, महद्भ्याम् इत्यादीनि अन्यानि अपि रूपाणि तत्र महच्छब्दस्य अथवा तकारान्तेषु प्रथमस्य अस्य महत् इति शब्दस्य अस्माभिः साधितानि. ततः अनन्तरं धीमत् शब्दः मतुप्रत्ययान्तः तत्र कथं सिद्ध्यति, नाम मूलशब्दः कथं तद्धितान्तः सिद्ध्यति इति अस्मिन् विषये अस्माभिः तत्र चर्चा कृता. तत्र धीः अस्य अस्ति अथवा अस्मिन् अस्ति इत्यस्मिन् अर्थे तदस्यास्त्यस्मिन् इति मतुपित्यनेन मतुप्रत्ययः. धीमत् इति शब्दः च तत्र अस्माभिः साधितः. तत्र उपधादीर्घार्थं सूत्रम् अस्माभिः आरब्धम् अत्वसन्तस्य चाधातोः इति. इदं सूत्रं पठ्यमानं वर्तते. गतपाठे अस्य सूत्रस्य अर्थस्य विषये अस्माभिः तत्र चर्चा कृता. तत्र सूत्रस्य अर्थः दृष्टः. अत्वन्तस्य उपधायाः दीर्घः स्यात्. अतु यस्य अन्ते तस्य उपधायाः या वर्तते अथवा उपधावर्णः यः वर्तते तस्य दीर्घो भवति. सम्यक्. धातु भिन्न असन्तस्य च असम्बुद्धौ सौपरे. धातु भिन्नः तु यः असन्तः वर्तते शब्दः तस्यापि दीर्घः भवति यदा सम्बुद्धिभिन्नः सुप्रत्ययः परतः भवति तदा. सम्यक्. तदनन्तरं एतावान् मूले पठितः विषयः गतपाठे अस्माभिः दृष्टः. गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्. अत्वसन्तस्य अतु इति लुप्तषष्ठीकं पृथक्पदम् अङ्गविशेषणत्वात् तदन्तविधिः अधातोरिति असन्तविशेषणं नोपधायाः इत्यतः उपधाया इत्यनुवर्तते. अत्वन्तस्य धातुभिन्नासन्तस्य च उपधायाः इति लभ्यते. सर्वनामस्थाने च असम्बुद्धौ इत्यतः असम्बुद्धौ सौ च इत्यतः सौ ढ्रलोपे इत्यतः दीर्घः इति चानुवर्तते. तदाह अत्वसन्तस्येत्यादिना इति. एतावान् व्याख्यायाः भागोऽपि स्पष्टः. आहत्य एतावान् विषयः अस्माभिः गते पाठे पठितः. अयञ्च अस्माकं क्रमे पञ्चषष्टितमः पाठः हलन्तपुल्लिङ्गप्रकरणस्यास्य प्रवृत्तः. अधुना तावत् हलन्तपुल्लिङ्गप्रकरणस्यास्य षट्षष्टितमः पाठः अस्माकं क्रमे अग्रे भवति आरब्धः. तत्र अग्रे पठ्यते. तर्हि एतावता स्थितिः का वर्तते. धीमत् सु. सम्यक्. धीमत् इत्यस्य अत्वन्तं वर्तते इति वयं जानीमः. यतोहि यः अत्र प्रत्ययः विहितः वर्तते सः नाम तस्मिन् प्रत्यये अतु इति भागोऽपि वर्तते. मतुप् मतुप् पकारस्य इतसंज्ञां कुर्मः यदि तर्हि मतु इति अवशिष्यते. मतु इत्येतस्मिन्नेव अतु इत्यपि वर्तते. यद्यपि पश्चात् उकारस्यापि इतसंज्ञा नाम तत्र श्रवणं न भवति.
सम्यक्। तस्यापि ततः निवृत्तिः भवति। उकारः उच्चारणार्थकः एव तत्र अस्ति इति च पठितम् अस्माभिः गते पाठे। आम्, तर्हि अत्र धीमत् सु इत्यवस्थायां दीर्घेण भाव्यं खलु, धीमात् सु, परन्तु अत्र कश्चन पक्षः सः अस्ति उपस्थाप्यमानः। कथयति ननु कृते अकृते च दीर्घे, नाम दीर्घः क्रियेत अथवा न क्रियेत, प्रवृत्त्यर्हस्य, प्रवृत्त्यै अर्हः प्रवृत्त्यर्हः, प्रवृत्त्यर्हस्य नुमो नित्यत्वात्, नाम अत्र नुम् यः वर्तते सः नित्यतया प्रवर्तेत। मकारात् मकाराकारात् नुमि, नुमि कृते नाम धीमत् सु इत्यवस्थायाम्, अपि च केन सर्वनामस्थाने चासम्बुद्धौ, एवं खलु, सर्वनामस्थाने चासम्बुद्धौ इत्यनेन किल, अथवा उगिदचां सर्वनामस्थाने, सत्यम्, उगिदचां सर्वनामस्थाने धातोः इति। सर्वनामस्थाने चासम्बुद्धौ इति तु उपधा दीर्घविषयः किल, सत्यम्। तदेव धातोः उगितः न लोपिनः अञ्चतेः च नुम् स्यात् सर्वनामस्थाने परे इत्युच्यते। अपि च इति उगिदचां सर्वनामस्थाने, अपि च सर्वनामस्थाने चासम्बुद्धौ, एतेन तु सर्वनामस्थाने परतः असम्बुद्धौ उपधः यः दीर्घः इत्युच्यते। वानवः, परन्तु प्रकृते तत्र नुमागमः सत्यं, मूलेऽपि निर्दिष्टमेव खलु, अत्वसन्तस्य च धातोः तत्र नैव अग्रे आगमिष्यति। अस्मिन् विषये विचारः अग्रे लप्स्यते। यतोहि सूत्रार्थं सामान्यतया वयं जानीमः एव, सामान्य किं विशेषतया अपि जानीमः। कस्य सूत्रार्थः? उगिदचां सर्वनामस्थाने धातोः। तत्र धातोः इत्युक्तं चेत् तर्हि सद्यः अस्माकं सविधे धातुः नास्ति खलु। अस्माभिः तु कस्माच्चित् प्रातिपदिकात् किञ्चन प्रत्ययः विहितः वर्तते। मानवः अधातोः इत्युक्तं, क्षन्तव्यः, अहमेव भ्रान्तः अस्मि। अधातोः उगितः इति उक्तं। तर्हि धातुभिन्नः अस्ति एव खलु, कः? धीमत् इति। अस्तु, तर्हि प्रकृते आगच्छामः, व्याख्यायां पूर्वपक्षं शृणुमः। ननु कृते अकृते च दीर्घे प्रवृत्त्यर्हस्य नुमः, नाम उगिदचां सर्वनामस्थाने अधातोः उगितत्वं च मतुपः यदि ग्राह्यम्, उगिदन्तत्वं यदि ग्राह्यं तर्हि तत्र विद्यमानः यः उकारः सः उच्चारणार्थकः न कथनीयः, सः तर्हि इतिसंज्ञकः कथनीयः वा न? व्याख्यात्र पूर्वम् उच्चारणार्थकः इत्युक्तं, पश्यन्तु। धीशब्दात् मतुः पकारः इति उकारः उच्चारणार्थः। अस्तु, पश्यामः। कथयति ननु कृते अकृते च दीर्घे प्रवृत्त्यर्हस्य नुमः नित्यत्वात्।
नाम दीर्घः विधीयेत अथवा न विधीयेत केन अत्वसन्तस्य च धातोः इत्यनेन उभयविधावस्थायामपि नुम् तु तत्र प्रवर्तते एव। मानव नुमस्तु तत्र प्रसक्तिः भवत्येव। परत्वमपि वर्तते नित्यत्वमपि वर्तते। नित्यत्वं कुतः? कृताकृतप्रसङ्गी यः विधिः सः नित्यः। एवं किल नित्यत्वात्। परत्वाच्च मकाराकारात् नुमि कृते नाम मकारोत्तरवर्ती यः नुम् वर्तते, क्षन्तव्यं मकारोत्तरवर्ती यः अकारः वर्तते तस्य नुम् अर्थात् मिदचोन्त्यात् परः इति परिभाषाबलात् तत्र धीमत् इत्यत्र मकारात् परतः यः अकारः तस्य नुम् स्यात्। कथयति नुम् कृते अत्वन्तत्वाभावात् नाम नुम् यदि यत्र कृतः तर्हि प्रकृते अत्वन्तत्वं न लभ्यते। एवं किल। तर्हि तु नकारः अन्ते लब्धः, नकारान्तत्वम् अस्य लभ्यते, अत्वन्तत्वं न लभ्यते। अत् अस्य अन्ते नास्ति तर्हि कथयति अत्वन्तत्वाभावात् कथमिह दीर्घः इत्यतः आह तर्हि तत्र दीर्घः कथं स्यात्? अतः उच्यते किमुच्यते? परमिति मूले पश्यन्तु। परं नित्यञ्च नुमं बाधित्वा परशास्त्रमपि वर्तते उगितजामसर्वनामस्थाने अधातोः कस्यापेक्षया अत्वसन्तस्य च धातोः इत्यस्य अपेक्षया। एवं खलु नित्यत्वं तु अस्ति एव। कृताकृतप्रसङ्गे यः विधिः सः नित्यः इति न्यायं पुरस्कृत्य। एवं खलु नाम तत्र दीर्घे कृते वा अकृते वा उभयथापि यः प्रवृत्तिम् अर्हति। कथयति वचनसामर्थ्यादिति मूले उक्तं परं नित्यं च नुमं बाधित्वा वचनसामर्थ्यात् आदौ दीर्घः इति। नाम इदं वचनं यत् कृतम् इदं वचनं नाम किं वचनम्? अत्वसन्तस्य च धातोः। एवं खलु एतद् वचनारम्भसामर्थ्यादेव प्रकृते आदौ तत्र दीर्घः एव भवति। कुतः कथयति नाम अन्यथा निरवकाशत्वापत्तिरिति भावः। अन्यथा अत्वन्तस्य विषये इदं सूत्रं निरवकाशत्वं लभ्येत, निरवकाशत्वं लभेत। यदि तु निरवकाशत्वम् अस्य सूत्रस्य अत्वन्तविषये सञ्जातं तर्हि व्यर्थं खलु भविष्यति सूत्रम् अथवा सूत्रे अतु ग्रहणं, तस्य वैयर्थ्यं खलु भविष्यति। एवं खलु वैयर्थ्यं तु न भवति। नाम व्यर्थम् एव स्यात् यदि तर्हि अस्य ग्रहणमेव कुतः अत्र कुर्यात्? अतः ग्रहणं कृतम् अर्थात् वचनं कृतम्, एतद् वचनं पठितम्, एतद् वचनसामर्थ्यादेव प्रकृते परं नित्यम् अपि नुम् अत्र बाधितं भवति। नाम अपवादः एषः भवति इति भावः। निरवकाशत्वात् तस्य अपवादत्वं भवति। नाम तत्र येन नाप्राप्तिन्यायः अपि उपतिष्ठते खलु। नाम निश्चयेन प्रकृते नुं प्राप्यमाणः वर्तते तथापि कश्चन विधिः तत्र आरब्धः वर्तते इति कृत्वा सः अपवादः भवति। अतः एव नुमं बाधित्वा इत्युच्यते। वचनसामर्थ्यादेव अत्र दीर्घो भवति इति भावः। कथयति दीर्घे कृते नुमित्यर्थः। नाम दीर्घम् आदौ कुर्याम तदनन्तरं प्रकृते नुमं कुर्याम इति। एवं खलु कथयति। आं तर्हि दीर्घः जातः। का स्थितिः जाता? धीमात् सु
धीमात् सु इत्यवस्थायाम् अग्रे कथयन् अस्ति। नाम अधुना नुमागमः खलु कर्तव्यः वर्तते, परन्तु तत्रापि कश्चन क्लेशः अस्ति। तदेव कथयति, विप्रतिषेधे यद्बाधितं तद्बाधितम् एव इति तु अनित्यं। नाम एतादृश विप्रतिषेधे सति, तुल्यबलविरोधे सति यस्य सकृतबाधः कृतः तस्य बाधः कृतः, अथवा यद्बाधितम् एकवारम् अभूत् तद्बाधितम् अभूत्, पुनः तस्य प्रवृत्तिः न भवति। विप्रतिषेधे यद्बाधितं तद्बाधितं तावदेव, पुनः सः तस्य प्रवृत्तिः वा तस्य उज्जीवनं वा न भवति। कथयति इति तु अनित्यं। नाम सोऽयं सिद्धान्तः अथवा सा एषा परिभाषा, विप्रतिषेधे यद्बाधितं तद्बाधितमेव अनित्यरूपा वर्तते। कुतः? पुनः प्रसङ्गविज्ञानात् सिद्धम् इत्युक्तेरिति भावः। पुनः प्रसङ्गे उपस्थिते सति, प्रसङ्गस्य विज्ञाने सति यद्बाधितं तस्य पुनरपि प्रवृत्तिः भवति। पुनरपि तस्य समाने एव लक्ष्ये, तत्र समाने एव स्थले सिद्धिर्जायते, पुनः तस्य तत्र उपस्थितिः भवति। प्रसङ्गविज्ञानञ्च लक्ष्यानुरोधकं भवति। लक्ष्यं साधनीयम् अस्ति, तत्र नुम् अपेक्षितः वर्तते, नुमः प्रसङ्गः, नाम तस्मिन् प्रसङ्गे सति नुमः अपेक्षा वर्तते इति सर्वम् आलोड्य विप्रतिषेधे यद्बाधितं तद्बाधितमेव इति तत्र न प्रवर्तते। विप्रतिषेधे यद्बाधितं तद्बाधितम् इति तु तत्रैव प्रवर्तते यत्र बाधितस्य पुनः प्रवृत्तौ, सकृत् बाधितस्य पुनः प्रवृत्तौ अनिष्टता जायमाना वर्तते, अथवा इष्टप्रयोगस्य प्रसङ्गः नास्ति, तत्रैव तस्य प्रवृत्तिः। नाम सर्वमिदं प्रयोगानुसारी। पुनः प्रसङ्गविज्ञानात् सिद्धं किञ्च विप्रतिषेधे यद्बाधितं तद्बाधितम् इति अनयोः द्वयोः न्याययोः विषये अस्माभिः पूर्वं व्याख्यायां क्वचित् चर्चितम् आसीत्। अतः पुनः अस्य श्रवणेन अयं विषयः अत्र सन्दर्भानुरोधेन आगतः वर्तते। नाम तदेव, पुनः अस्य श्रवणेन अयं विषयः पुनः अस्माकं दार्ढ्यं प्राप्नुयात् अवगमनाय। अस्तु, ततः अग्रे कथयति, धीमान् इति कथयति। दीर्घे नुमि, नाम आदौ अत्वसन्तस्य च धातुः इत्यनेन दीर्घो भवति। धीमात् सु नुं भवति, धीमान्नत् सु कथयति। हल्ङ्यादिलोपे नाम सोर्लोपः भवति, धीमानत्। तदनन्तरं कथयति संयोगान्तलोपे इति रूपमिति भावः। तर्हि संयोगान्तलोपत्वात् प्रकृते संयोगान्तस्य लोपः इत्यनेन तकारस्य लोपे सति धीमान् इति रूपं सिद्धं भवति। एवं खलु? एवं तर्हि अत्र तदेव अस्मिन् विचारे तत्र मतुप् इत्यत्र उकारान्तः, नाम तस्य उकारः यः वर्तते सः उकारः उच्चारणार्थः वर्तते इति यदि उच्यते, तर्हि तत्र काचित् विप्रतिपत्तिः अस्ति एव खलु। अधातोः उगितः इत्युच्यते, न लोपिनः अञ्चतेश्च नुं स्यात्। तर्हि उकारः यः उच्चारणार्थः वर्तते इति यद् व्याख्यात्रा उक्तं तत्तु प्रायः न सङ्गच्छेत इति भाति खलु। तदस्यास्त्यस्मिन्निति इत्यत्र मतुपः विषये पठितं, परन्तु तत्र टीकाकर्तृभिः तत्र गत्वा बालमनोरमाकारः कथयन् अस्ति। उपावितौ नाम मतुप् इत्यत्र उकारः यः वर्तते
सम्यक्। अपि च पकारः यः वर्तते इत्यनयोः द्वयोः इत् संज्ञा वर्तते। सम्यक्। अतः व्याख्यातुः अत्र प्रमादः गृहीतो अभूत्। सः नितान्तम् अविचिन्त्य अत्र उक्तवान् यत् उकारः उच्चारणार्थकः वर्तते। अतः नूनमेव अस्माभिः अत्र पादटिप्पण्यां लेखितुं शक्यते। तत्र इत् संज्ञकः एव इति लेखनीयम्। अन्यथा उगिदचाम् उगिदचां सर्वनामस्थाने अधातु उगिदचाम् इति नुं न प्रवर्तेत। सम्यक्। अपि च अस्माभिः तदस्यास्त्यस्मिन्निति मतुः इत्यत्र बालमनोरमा दृष्टा एव। यदि भवन्तः इच्छन्ति तर्हि भवन्तः अपि तत्र गत्वा तत्रत्यां बालमनोरमां द्रष्टुं शक्नुवन्ति। तत्र साक्षादेव उक्तवान् अस्ति अयमेव ग्रन्थकारः यत् उकारः उपावितौ इति उक्तवान् अस्ति। तत्र चिन्ता नास्ति। कदाचित् एतादृशाः सम्भ्रमाः कदाचित् धाराप्रवाहरूपेण अस्माकं कथने वा लेखने वा क्वचित् प्रवर्तन्ते। ते अस्माभिः मिथः तं विषयम् अवगत्य परिष्करणीयाः भवन्ति। ते सम्भ्रमाः अथवा ते प्रमादाः अथवा ते दोषाः भवतु। एतेन अस्माकं वयं कियत् प्रामाण्येन चिन्तयन्तः स्मः इति परिष्करणम् अस्माकीनम् अपि जायते। अस्तु नाम। आम्, तर्हि धीमान् इति सिद्धम्। अग्रे द्वितीया नाम प्रथमाविभक्तेः द्विवचने कथं धीमन्तौ इत्येव खलु। बहुवचने धीमन्तः। सम्यक्। प्रकृते अत्वन्तम् अस्ति चेदपि दीर्घो न भवति वा? कुतः न भवति? कः सूत्रार्थः? अत्वन्तस्य उपधायाः दीर्घः स्यात् धातुभिन्न असान्तस्य असम्बुद्धौ सौकर्यां केवलसुप्रत्ययपरतः अयं दीर्घः। सुप्रत्ययः यदा परतः वर्तते तदैव अयं दीर्घः, नान्यथा। सम्यक् इति स्मर्तव्यं। भवतु। ततः अग्रे प्रथमा जाता सम्बोधने कञ्चन विशेषं कथयन् अस्ति। व्याख्याता तत्र इङ्गितं करोति हे धीमन्निति। मूले अपि उक्तं, मूले प्रथमा अपि उक्ता वर्तते। सम्बोधने प्रथमायाम् एकवचने उच्यमानमस्ति हे धीमन्। कथयति असम्बुद्धौ इत्युक्तेः न दीर्घः इति भावः। वानवः यतोहि असम्बुद्धौ सौ इत्युच्यते। सम्बोधने तु यः सुप्रत्ययः तस्य तु सम्बुद्धिः इति संज्ञा भवत्येव। एकवचनं सम्बुद्धिः इत्यनेन। सम्यक्। अतः दीर्घो न भवति। हे महन् नुं तु भवति। हे महन् क्षन्तव्यः। हे धीमन् इति नुं तु भवति। तावदेव। सोर्लोपः भवति। संयोगान्तस्य लोपः इत्यनेन तकारस्य लोपः अत्रापि पूर्वदेव भवति। हे धीमन् इति रूपं च सिद्धं भवति। सम्यक्। अग्रे कथयति शसादौ महद्वत्। नाम शसादिः यदा परतः भवति तदा महच्छब्दवत् रूपाणि अत्र भवन्ति। कथं तर्हि? आम्, सम्बोधनद्विवचने बहुवचने चापि प्रथमावदेव रूपाणि। हे धीमन्तौ, हे धीमन्तः। तर्हि द्वितीया धीमन्तं, धीमन्तौ, धीमतः।
व्याख्याता कथयन्नस्ति असर्वनामस्थानतया शसादौ नुमभावादिति भावः। तत्र नुम् न भवति। सर्वनामस्थाने परतः एव उगितिजां सर्वनामस्थाने अधातोः इत्यत्र सर्वनामस्थानसंज्ञकः यः वर्तते सुट् तस्मिन् परतः एव नुम् भवति इति भावः। कथयति आम् अस्तु अग्रे भिन्नः नाम एतत् सम्बद्धाः एव केचन विचाराः सन्ति। आदौ अन्यानि अपि रूपाणि उक्त्वा अत्र समापयामः। नाम अस्य सिद्धिविचारः रूपसिद्धिविचारः विचारं समापयामः इति भावः। अस्तु तृतीया धीमता धीमद्भ्यां धीमद्भिः, चतुर्थी धीमते धीमद्भ्यां धीमद्भ्यः, पञ्चमी धीमतः धीमद्भ्यां धीमद्भ्यः, षष्ठी धीमतः धीमतोः धीमतां, सप्तमी धीमति धीमतोः धीमत्सु इति। एवं खलु। ततः अग्रे कथयति व्याख्याता अत्वसोः इति वक्तव्ये अन्तग्रहणं तु अत्वन्तमात्रग्रहणार्थम्। एवं खलु। अत्वसन्तस्य च धातोः इति खलु उक्तम्। अत्वसोः अधातोः अत्वसन्तस्य चाधः अत्वसन्तस्य च अधातोः इति उक्तं खलु। सत्यं तस्य स्थाने तदेव कथयन्नस्ति। नाम अत्वसोः इति वक्तव्ये अत्वसोः अधातोः अथवा अत्वसोरधातोः इत्यपि सूत्रं खलु वक्तुं शक्यते स्म। परन्तु तथा न उक्त्वा कथयन्नस्ति इति वक्तव्ये अन्तग्रहणं तु अत्वन्तमात्रग्रहणार्थम् इति। अन्तग्रहणं यद् वर्तते तत्तु अत्वन्तमात्रस्य ग्रहणार्थं कृतं वर्तते। कथयति कुतः इदमुच्यमानं वर्तते कथयति अन्यथा उपदेशे ये अत्वन्ताः त एव गृह्येरन्। एवं खलु। नाम उपदेशावस्थायां ये अत्वन्ताः वर्तन्ते तेषामेव ग्रहणमत्र स्यात्। कथयति न तु मतुबादयः, परन्तु मतुबादीनां ग्रहणमत्र न स्यात्। कथयति न ह्येते उपदेशे अत्वन्ताः इत्याहुः। नाम उपदेशावस्थायाम् एते अत्वन्ताः न सन्ति। उपदेशावस्थायां तु मतुप् पकारान्तः अथवा उपन्तः उबन्तो वा वर्तते उप् अन्ते यस्य, अथवा पकारान्तः पकारः अन्ते यस्य। सम्यक्। अतः नाम अत्वन्तमात्रस्य ग्रहणं यथा भवतु तदर्थम् अन्तग्रहणं कृतं वर्तते। अन्यथा अत्वसोः इति नाम अत्वसोरधातोः इति सूत्रं कुर्मः चेदपि इष्टसिद्धिः भवति स्म इति। एवं खलु। परन्तु तदेव वस्तुतः इष्टसिद्धिः न भवति स्म इति एव उच्यमानं वर्तते। अत्वन्तमात्रग्रहणं तत्र अपेक्षितं वर्तते। तद् उपदेशे साक्षात् अत्वन्तः उक्तः अथवा नोक्तः। उपदेशः यः उक्तः तस्य उपदेशस्य कश्चन एकः भागो वा अत्वन्तः अस्ति, तस्यापि अत्र ग्रहणं भविष्यति। यथा मतुपः अतु इति अस्माभिः गृहीतः प्रकृते। सम्यक् इत्याहुः। नाम इति कथयन्ति केचन अभियुक्ताः विद्वांसः इति। क्व कथयन्ति इति तु द्रष्टव्यं। नागेशादयः एव स्युः भवतु। नाम अग्रे कथयति ननु अधातोः इत्येतत् असन्तस्य एव अत्वसन्तस्यापि विशेषणं कुतः न। एवं खलु। तत्र पश्यन्तु सूत्रार्थं विचारयन्तु। अत्वन्तस्य उभधायाः दीर्घः स्यात् धातुभिन्नस्य असन्तस्य। नाम अधातोः इति असन्तस्य एव विशेषणं भवति। अतः धातुभिन्नस्य असन्तस्य इति लभ्यते।
तर्हि अत्र किमुच्यमानं वर्तते, ननु अधातुः इति असन्तस्य इव एव इति न, असन्तस्य इव अत्वन्तस्यापि विशेषणं कुतः न अत्वन्तस्यापि विशेषणत्वेन कुतः तन्न स्वीक्रियते इत्यतः आह धातोः अपि इति। मूले पश्यन्तु, धातोः अपि अत्वन्तस्य दीर्घः नाम तत्र धातुः यः वर्तते कश्चन, सः यदि अत्वन्तः वर्तते तर्हि तस्यापि अत्र दीर्घः भवितुम् अर्हति। कथयति, अत्वन्तस्य धातुत्वे अपि दीर्घार्थम्, अत्वन्तं यत्किमपि वर्तते, यथा अत्वन्तं धीमत् इत्येव अस्ति, धीमत् इति शब्दः अथवा तत्सदृशः अन्यः शब्दः यथा गोमत् इति अस्ति। कदाचित् कस्याञ्चित् अवस्थायाम् अत्वन्तं यदि प्राप्नुयात्, एवं खलु, नैव धातुत्वं यदि प्राप्नुयात् तर्हि तादृशस्यापि दीर्घः भवतु, एवं खलु। अत्वन्तस्य धातुत्वेपि दीर्घार्थं किं, परन्तु किं दीर्घार्थं मानव पूर्वं प्राक्तनपङ्क्तौ किमुक्तं, ननु अधातुः इत्येतत् असन्तस्य एव अत्वन्तस्यापि विशेषणं कुतो न स्यात् इत्यतः धातोरपि, मूले पुनः द्रष्टव्यं, धातोः अपि अत्वन्तस्य दीर्घः भवति सत्यं, परन्तु व्याख्याता तत्र अन्यां जिज्ञासामपि उत्पादयन्नस्ति। किं कथयन्नस्ति, अत्वन्तस्य धातुत्वेपि दीर्घार्थं, परन्तु दीर्घार्थं किं, दीर्घाय इदं दीर्घार्थं, एवं खलु, किम् अन्तग्रहणम् इति वा इत्येव भाति, यतोहि इतः गतविचारे अन्तग्रहणम् अस्माभिः कृतम्। अत्र च अपि यः पठितः, धातोः अपि अत्वन्तस्य दीर्घः, तर्हि अपिना तत्र अयं सिद्धान्तोऽपि बोध्यः इति भावः। कथयति, अधातोः इत्येतस्य अन्तविशेषणत्वं नाश्रितम् इत्यर्थः। किं, पुनः पश्यामः, अधातोः इत्येतस्य अत्वन्तविशेषणत्वं नाश्रितम् इत्यर्थः। तत्र अधातोः इति पठितं वर्तते सूत्रे, तस्य अत्वन्तविशेषणत्वं नाश्रितं, नाम अत्वन्तस्य तद्विशेषणत्वं न भवति इति उच्यते। तर्हि कस्य विशेषणं तत्, असन्तस्य एव विशेषणम्। अतः एव उक्तं खलु तत्र धातुभिन्नस्य असम्बुद्धौ सौपरे इति। अयमेव पक्षः खलु आरब्धः। किं, ननु अधातोः इत्येतत् असन्तस्य अत्वन्तस्य विशेषणं कुतो न स्यात्, केवलस्य असन्तस्य एव विशेषणत्वम् अधातोः इति कुतः इति चेत् एतदर्थम्, अत्वन्तं यदि क्वचित् धातुभूतम् अस्ति तर्हि अपि तत्र नाम दीर्घः भवतु, तदर्थं तत् किं स्थलं कथं धातुत्वं प्राप्नोति इति तु यद्यपि पठनीयम् अस्ति अग्रे, तद् एतावता न श्रुतमस्ति अस्माभिः, सम्यक् तद्विषये तु पठनीयम् अस्ति। अत्वन्तस्य धातुत्वं कथं भवति तत्तु ज्ञातव्यं वर्तते, परन्तु अत्र सिद्धान्तः यः उक्तः सः अत्र सुष्ठुतया अवधारणीयः बुद्धौ, अग्रे स्पष्टता तस्य भविष्यति यदा वयम् उदाहरणमुखेन एतं सिद्धान्तं श्रोष्यामः। असन्तस्य यद्यपि सद्यः उदाहरणं न दत्तं वर्तते, तत् सकारान्तेषु एव कदाचित् चिन्तनं क्रियेत, तस्य सकारान्ताः
सकारान्ताश्च एतावता अथवा असन्ताः ये वर्तन्ते ते एतावता नास्माकं पुरतः सन्ति उपस्थिताः। सम्यक्। एवं तर्हि प्रकृते असन्तस्यैव अधातोः इति विशेषणं वर्तते, न तु अत्वन्तस्य। तद् कुतः इति चेत् यदा अत्वन्तं क्वचित् धातुत्वम् अपि प्राप्नोति तदा अपि तत्र दीर्घः भवतु, नाम तस्य धातुत्वे सत्यपि तत्र उपधादीर्घः भवतु तदर्थम्। अर्थात् तदेव अन्तिमां पङ्क्तिम् अत्र पश्यन्तु, नाम सिद्धान्ते अधातोः इत्येतस्य विशेषणत्वं नाश्रितम् इति। यतोहि अधातोः इति अत्वन्तस्यापि विशेषणत्वेन आश्रीयेत तर्हि क्लेशः कः? यदा तदेव अत्वन्तं धीमत वा गोमत वा यदा धातुत्वं प्राप्नोति तदा दीर्घं न प्राप्नुयात्, परन्तु तत्रापि दीर्घत्वम् अपेक्षितं। धातुत्वं कथं प्राप्नोति इति तु पठनीयम् अस्ति इति मया उक्तमेव। सम्यक्। अतः तदित्थम् अत्र व्याख्यानबलात् अधातोः इति विशेषणं तत्र अतु इत्यस्य नास्ति, परन्तु असन्तस्य इत्यस्य एव वर्तते। तद् इतोपि पूर्णतया उदाहरणं पठित्वा स्पष्टीभविष्यति। अस्तु, अग्रे उच्यते, ननु धातुपाठे अत्वन्तधातुरप्रसिद्धः इत्यत आह। नाम धातुपाठं यदा वयं पश्यामः तत्र अत्वन्तधातुः नाम अतु यस्य अन्ते भवतु तादृशः धातुः अप्रसिद्धः वर्तते। तन्नाम न दृश्यते, न श्रूयते। पश्यन्तु, साक्षात् नास्ति इति वक्तुमपि धैर्यं न कृतवान् कः व्याख्याता। अतः कथम् उक्तवान्? अप्रसिद्धः इत्युक्तवान्। मय्यपि आक्षेपः न लग्नः भवतु, कार्यमपि सिद्ध्येत्, ग्रन्थे उक्तः विषयः अपि अत्र स्पष्टतां गच्छेत्। सम्यक्। तर्हि तत्र नाम अप्रसिद्धः वर्तते, नाम न स्यात् इति, न दृश्यते इति भावः। अस्तु इत्यतः आह। नाम अस्तु, तर्हि धातुपाठे यदि अप्रसिद्धः तर्हि कथम् अत्वन्तं किमपि नाम किमपि शब्दरूपम् अत्वन्तं धातुः कथं भवितुमर्हति? तस्य धातुत्वस्य एव सम्पादनाय अग्रे इदानीं काश्चन युक्तयः उच्यमानाः वर्तन्ते, ताः अस्माभिः पठनीयाः। किं कथयति? गोमन्तमिति मूले पश्यामः। गोमन्तम् इच्छति, गोमान् इवाचरति इति वा, क्यजन्तात् आचारक्विबन्तात् वा कर्तरि क्विप् इति द्विधा अत्र धातुत्वं सम्पाद्यते। नाम सरलतया आदौ यदि कथयामि, अस्य सर्वस्यापि विचारस्य अन्तः प्रवेशनादपि पूर्वं कथयामि, यदि अत्वन्तानां तत्र नामधातुत्वं सम्पाद्यते, नैव सनाद्यन्तत्वं सम्पाद्यते। नाम सनादिः कश्चन, सनादिषु विद्यमानः कश्चन प्रत्ययः तत्र विधीयते, एवं खलु? तर्हि तत्र सनाद्यन्तत्वात् धातुसंज्ञा भवति। कथं भवति? तत्र प्रकारद्वयम् उक्तम् अस्ति। गोमान् इव आचरति, मूले पश्यन्तु, गोमान् नैव, गोमन्तम् इच्छति इति एकः अर्थः, गोमान् इवाचरति वा इति अपरः अर्थः कथ्यते। इति वा क्यजन्तात् आचारक्विबन्तात् वा कर्तरि क्विप्।
प्रकृते नाम गोमन्तम् इच्छति इत्यस्मिन् अर्थे क्यच् प्रत्ययः विधीयते। गोमान् इव आचरति इत्यस्मिन् अर्थे आचार क्विप् नाम तद् आचरति इत्यस्मिन् अर्थे क्विप् प्रत्ययः विधीयते। ततः कर्तरि क्विप्, तदनन्तरं कर्तृर्थे अत्र क्विप् प्रत्ययः विधीयते इति भावः। अत्र व्याख्यात्रा विस्तरेण वक्ष्यते। वयं सामान्यतया सद्यः मूलपङ्क्तिं विचारयन्तः स्मः। एवं खलु, नाम गोमन्तम् इच्छति इत्यस्मिन् अर्थे यः क्यच् विधीयते अथवा गोमान् इव आचरति इत्यस्मिन् अर्थे आचार क्विप् विधीयते इत्येतत् प्रत्ययद्वयं सनादि भवति। सनाद्यन्तत्वात् धातुत्वं गोमतशब्देन लभ्यते। परन्तु प्रक्रिया का? क्यचः य इति क्व गतः अथवा क्यच् इति क्व गच्छति? यतोहि क्यचि सति तु अत्वन्तत्वं न स्यात् शब्दस्य। अपि च क्विप् विधीयते, सः क्विप् क्व गच्छति इति चेत् एषु विषयेषु अस्माभिः कुमारीव आचरति, कुमारीम् इच्छन् इत्यादि प्रयोगपठनवेलायां श्रुतं वर्तते। तथापि तत्र श्रुतः विषयः इदानीं प्रकृतिविषयं श्रुत्वा इतोपि स्पष्टतां यास्यति। सम्यक् कथयति। व्याख्यानम् अनुसरामः अधुना। कथयति आचरति वा इत्यनन्तरम् इत्यर्थे इति शेषः। नाम मूले गोमन्तम् इच्छति, गोमान् इवाचरति वा इत्यर्थेन, इत्यर्थे इति योजयन्ति यदि, तर्हि इतोपि वाक्यं सरलतया अवगतं स्यात् इति भावः। इत्यर्थे। सम्यक् अग्रे कथयति। गोमन्तम् इच्छति इत्यर्थे इदानीं पृथक् पृथक् उभयत्र कथयन्नस्ति। सुप आत्मनः क्यच् इति क्यचि नाम प्रकारद्वयं खलु उक्तम् अस्य धातुत्वसम्पादनाय। क्यचि सति क्विपि सति च। तत्र क्यचि आदौ व्याख्यात्रा स्पष्टता क्रियमाणा वर्तते। कथयति स्वात्मनः क्यच् इति क्यचि। एवं खलु। तर्हि तत्र क्यचः य अवशिष्यते। का स्थितिः जायते? गोमत् य। वस्तुतः प्रकृते विग्रहः कथं क्रियते? मूले उक्तः अस्ति विग्रहः। गोमन्तम् इच्छति, गोमान् कश्चन वर्तते, गावः अस्य सन्ति अथवा गावः अस्मिन् ग्रामे सन्ति, सः गोमान् भवति। सम्यक्। अत्र तर्हि गोमत् क्यच् कथयति। क्यचि कथयति नः के इति नियमात् पदत्वाभावात् जष्ट्वाभावे नः के इत्यनेन तत्र पदत्वं न सम्भवति। यतोहि क्यचि परतः नान्तस्य एव पदत्वं, नान्यस्य। अतः प्रकृतिपदत्वं नास्ति गोमत् इत्यस्य। कथयति पदत्वाभावात् जष्ट्वाभावेन जष्ट्वमपि न भवति। नाम गोमत् य इत्यवस्थायां गोमत् इत्यत्र यः तकारः वर्तते तस्य तकारस्य स्थाने जष्ट्वेन दकारोऽपि न आगच्छति। कथयति गोमत्यशब्दात्। तर्हि शब्दः कः लब्धः एतावता? क्यचि सति। क्यचि कचावितौ भवतः, नाम ककारः चकारः च इत्येतद्वयम् इतसंज्ञकं भवति। य इति अवशिष्यते। कथयति तर्हि य इति तेन सह आगत्य सम्मिलितौ भवति खलु। अतः अधुना गोमत्य इति शब्दः सिद्धः भवति। कथयति गोमत्यशब्दात् सनाद्यन्ता इति धातुत्वात्। न, सनाद्यन्ताः धातवः इति सूत्रमस्ति खलु। यतोहि अयं क्यच् सनादिः वर्तते। धातुत्वात् पश्यन्तु। तर्हि धातुत्वेन गोमत्य इति लब्धम्। तर्हि भवन्तः चिन्तयेयुः कथं गोमत्य इति लब्धं खलु, अत्वन्तं तु न लब्धं खलु। अयं धातुः क्यजन्तः लब्धः, अत्वन्तः तु न लब्धः खलु। अस्माभिः तु अत्वन्तस्य विषये चर्चा आरब्धा अस्ति खलु इति चेत् अग्रे
अत्र इतोपि अस्ति प्रक्रियायाः क्रमः, सः श्रोतव्यः। कथयति धातुत्वात् कर्तरि क्विप् नाम अस्य धातुत्वं सम्पाद्यते, सनाद्यन्ताधातवः। इदानीं धातुत्वम् अस्ति यदि, तर्हि पुनः अस्मात् कर्तृर्थे तत्र क्विप् प्रत्ययः विधीयते। सम्यक्। तर्हि कर्तरि अत्र क्विप् भवति, तदेव नाम कस्मात् गोमत्य इत्यस्मात् धातोः गोमत्य क्विप्। सम्यक्। क्विपः सर्वलोपो भवति। कथयति यस्य हलः अतो लोपः इति यलोपाल्लोपयोः। नाम तत्र यस्य हलः इत्यनेन यकारस्य लोपः भवति। किं लभ्यते? तत्र गोमत् आ, यतोहि यकारस्तु लुप्तः, गोमत् आ क्विप्। अतो लोपः, अकारस्यापि लोपः भवति, गोमत् क्विप्। क्विप् तु सर्वलोपी अस्ति इति वयं जानीमः, गोमत् इति अवशिष्यते। तदेव कथयन् अस्ति इति यलोपाल्लोपयोः गोमत् शब्दात् सुबुत्पत्तिः। नाम गोमत् इति यः शब्दः वर्तते तस्मात् सुपाम् उत्पत्तिना अथवा सुपः उत्पत्तिः भवति। सम्यक्। गोमान् गोमन्तौ गोमन्तः इति सिद्ध्यति। अग्रे रूपसिद्धिविषये विस्तरेण वक्ष्यते। तर्हि अत्र गोमत् इति शब्दः यः वर्तते, तत्र यः अतु भवति अथवा अत्वं तत्त्वं तु तस्य वर्तते एव, परन्तु सः धातोः अपि तत्र अवयवः सम्पद्यते। एवं खलु कृत्तद्धितसमासश्च इत्यनेन प्रातिपदिकसंज्ञा कृता चेदपि गोमत् इत्यत्र अत् इति यावान् भागः वर्तते तस्य सनाद्यन्ताधातवः इत्यनेन प्राप्ता या धातुसंज्ञा तस्याः तु अपायः न भवति इति अपि अस्माभिः तत्र प्रकृतिवदनुकरणं भवति इति पठनवेलायां श्रुतमासीत्। भवतु। अपरं प्रकारं कथयति। एवं खलु नाम धातुत्वं कथम् आयाति इति अस्माभिः अत्र श्रुतं दृष्टं। यद्यपि पुनः ततः क्विपं विधाय प्रातिपदिकत्वमेव वर्तते, परन्तु धातुत्वं तु न अपयाति इति। अस्तु। कथयति गोमान् इवाचरति इत्यर्थे तु, यतोहि मूले अर्थद्वयम् उक्तं खलु, गोमन्तम् इच्छति गोमान् इवाचरति। कथयति सर्वप्रातिपदिकेभ्यः क्विब्वा वक्तव्यः इति किञ्चन वार्तिकं, तद्वार्तिकम् अनुपदमेव अग्रे पठिष्यते अस्माभिः। कथयति क्विब्वा वक्तव्यः इति क्विपि, एतेन क्विप् इति प्रत्ययः विधीयते। सम्यक्। सनाद्यन्ताधातवः इति धातुत्वात्, नाम अयं क्विप् यः विहितः, कः सर्वप्रातिपदिकेभ्यः क्विब्वा विहितः, अयं सनादिषु पठ्यते इति अवधानं कर्तव्यम्। अयं कर्तृर्थकः क्विप् न, कृत्सु यः क्विप् पठ्यते सः न, अयं सनादिषु विद्यमानः क्विप् वर्तते। एवं खलु। कथयति सनाद्यन्ताधातवः इति धातुत्वात् कर्तरि क्विपि, कर्तरि अत्र क्विप् प्रत्ययः भवति। पुनः नाम तदेव क्विबन्तात् पुनः क्विप् भवति। आदौ अत्र नाम सर्वप्रातिपदिकेभ्यः क्विब्वा वक्तव्यः इति सनादिः क्विब् विहितः, तस्य सनाद्यन्ताधातवः इत्यनेन धातुत्वं भवति। पुनः धातुसंज्ञा द्वारा प्रकृते पुनः नाम धातुसंज्ञायाः अनन्तरमत्र पुनः क्विब् भवति इति भावः। सम्यक्। कर्तरि क्विपि सुबुत्पत्तिरिति भावः। सुपः अत्र उत्पत्तिः जायते इति। एवं खलु। ततः कथयति एवं विधात् गोमत् शब्दात् सौ। इदानीं पश्यन्तु, तादृशः गोमत् शब्दः अस्माभिः व्युत्पत्तिद्वयं पुरस्कृत्य साधितः। यत्र अत् इति वर्तते तस्य धातुत्वम् अपि अस्ति।
ततः अधातोः इति यदि उच्येत, नाम अधातोः इत्यस्य अन्वयः अत्वन्तेन सह अपि क्रियेत, तर्हि प्रकृते दीर्घः न भविष्यति इति भावः। अस्तु, तदपि कथयिष्यति व्याख्याता, परन्तु ततः नाम मुख्यः विचारः यः आरब्धः वर्तते, ततः बुद्धिः न अपसरतु एतदर्थं मध्ये मध्ये स्मारयन्नस्मि। अस्तु, कथयति एवं विधातु गोमतशब्दात् सौ नाम सुप्रत्ययः यदा परतः भवति अत्वसन्तस्य इति दीर्घे सति गोमात् सु कथयति उदिजाम् इति नुमि गोमानत् सु हल्ङ्यादि लोपे अर्थात् सोर्लोपः गोमानत् संयोगान्तलोपः इत्यपि वक्तव्यं। हल्ङ्यादिलोपे संयोगान्तलोपे च गोमान् इति रूपं वक्ष्यति इति अग्रे वक्ष्यति। सम्यक् तत्र कथयति तत्र गोमच्छब्दस्य क्यजन्तस्य आचारकुबन्तस्य च कस्य गोमच्छब्दस्य यतोहि द्विविधः पठितः खलु गोमच्छब्दः क्यजन्तः आचारकुबन्तश्च कथयति सनाद्यन्ताधातवः इति धातुत्वात् नाम सनाद्यन्ताधातवः इत्यनेन धातुत्वम् अस्ति। कथमस्य उगिदचाम् इति नुमागमः एवं खलु। इदानीं नाम दीर्घस्तु भवत्येव, तत्र क्लेशः नास्ति, यतोहि अधातोः इति तत्र न सम्बध्यते, क्व अत्वसन्तस्य च अधातोः, परन्तु अत्र अन्या काचित् समस्या उत्पन्ना वर्तते। अपि च एतत् समस्या व्याजेन अयं सिद्धान्तः सम्यक् अत्र श्रोतव्यः। स्त्रीप्रत्ययप्रकरणे यतोहि विस्तरेण अयं सिद्धान्तः तत्र पठिष्यते, अतः सम्यक् कथयति तदेव अयं पक्षः अत्र सम्यक्तया बुद्धौ स्थापनीयः। नाम पूर्वपक्षः यः वर्तते पुनः पठ्यते गोमच्छब्दस्य क्यजन्तस्य आचारकुबन्तस्य च सनाद्यन्ताधातवः इति धातुत्वात् कथमस्य उगिदचाम् इति नुमागमः। उगिदचां सर्वनामस्थाने अधातोः इत्युच्यते। तत्रापि अधातोः इति निषेधः वर्तते खलु, तदेव उक्तमग्रे। अधातोः एव उगितः नुंविधानात् एवं खलु। अयं तु धातुः अस्ति उगित्, यद्यपि कृतसंज्ञत्वात् प्रातिपदिकत्वमपि सम्पद्यते, परन्तु तस्य धातुधर्मः तु नापगच्छति खलु। कथयति उगितः नुंविधानात् नाम अधातोः एव उगितः नुंविधानं कृतं वर्तते इत्याशङ्क्य आह, अतः इति नाम आशङ्कां पुरस्कृत्य समाधानाय आरभते अथवा समाधानं कथयति। किम् उगिदचाम् इति सूत्रे इति एवं खलु मूले पश्यामः। उगिदचाम् इति सूत्रे अच्छग्रहणं नियमार्थम् इत्युच्यते। नाम तत्र अस्मिन् सूत्रे अचग्रहणं यद् क्रियते तद् नियमार्थं भवति। व्याख्याता कथयति उगितः सर्वनामस्थाने इत्येतावदेव सूत्रमस्तु वा न वा। अञ्चतेः उगित्वादेव सिद्धेः, अञ्चु गतिपूजनयोः इति धातुः पठितः खलु, सः उगित अस्ति एव खलु। अतः किमर्थम् अच्छग्रहणं तत्र कर्तव्यम् वा न वा। उदितां सर्वनामस्थाने अधातोः इत्युच्यते, तत्र अच् इति अस्ति, तत्र च लुप्तनकारः अञ्चु धातुः विवक्षितः भवति इत्यपि वयं पठितवन्तः। अञ्चते उगितत्वादेव सिद्धे कथयति अतः अजग्रहणम् अतिरिच्यमानं नियमार्थम् इत्यर्थः। नाम व्यर्थं स्यात् इदम् अचग्रहणम् अतिरिच्यमानं नाम तद् वैयर्थ्यापत्तिं प्राप्यमाणम् इति चेत् नियमार्थः वर्तते।
अतः अच् ग्रहणम् अतिरिच्यमानं नियमार्थं नाम नियमार्थं वर्तते। कः सः नियमः? नियमशरीरं तु अग्रिमपाठे वयं द्रक्ष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे एषः षट्षष्टितमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।